निर्विकल्पवादे अन्ते ईषद्भागः अवशिष्यते सः इदानीं पूर्यते। पूर्वं यत्र विशिष्टधीसामग्री वर्तते तत्र सविकल्पकं ज्ञानं, यत्र तु विशिष्टधीसामग्री नास्ति तत्र निर्विकल्पकम् इति उक्तम्। एवं तर्हि ज्ञानं यद्वर्तते तत्र ज्ञानं यदा अनुव्यवसाये भासते तदानीं ज्ञानविशेषणीभूतं ज्ञानत्वमपि भासते। यथा घटमहं जानामि इति अनुव्यवसाये घटविषयकं ज्ञानं ज्ञानत्वेन रूपेण भासते, स च अनुव्यवसायः ज्ञानत्वांशे निर्विकल्पकः। कुतः ज्ञानत्वे अन्यद्विशेषणं न भासते, अतः निर्विशेषणकवस्तुविषयकज्ञानमेव निर्विकल्पकं। ज्ञानं तु अनुव्यवसाये ज्ञानत्वेन रूपेण भासते, ज्ञानत्वं तु न केनापि रूपेण भासते, स्वरूपतः भासते। अतः अनुव्यवसाये ज्ञानत्वभानांशे निर्विकल्पकत्वम् अङ्गीक्रियते। ज्ञानभानांशे तु सविकल्पकत्वं। ज्ञानं तावत् विषयविशिष्टतया ज्ञानत्वेन च भासते इति कृत्वा ज्ञानांशभानं सविकल्पकं, ज्ञानत्वांशभानं निर्विकल्पकम् इति अङ्गीक्रियते। तथा च अनुव्यवसायः ज्ञानांशे विशिष्टविषयकत्वात् सविकल्पकः, ज्ञानत्वांशे निर्विशेषणकज्ञानत्वविषयकत्वात् निर्विकल्पकः इति ज्ञानविषयक अनुव्यवसाये सविकल्पकत्वं निर्विकल्पकत्वं चेति उभयमेव अङ्गीक्रियते। अंशभेदमादाय अविरोधात् विषयविशिष्टांशे सविकल्पकं, ज्ञानत्वांशे निर्विकल्पकम्। अतः एकस्मिन्नेव ज्ञाने निष्प्रकारकत्वरूपं निर्विकल्पकत्वं, सप्रकारकत्वरूपं सविकल्पकत्वं च वर्तते। एवञ्च निर्विकल्पकत्वं सविकल्पकत्वं च न जातिः इति उक्तं भवति। यदि निर्विकल्पकत्वं सविकल्पकत्वं च जातिः स्यात् तर्हि साङ्कर्यमिति दोषः जायते। यथा निर्विकल्पकत्वं विहाय सविकल्पकत्वम् अयङ्गौः इत्यादि सविकल्पकज्ञाने वर्तते, सविकल्पकत्वं विहाय निर्विकल्पकत्वं गोत्वज्ञाने वर्तते। उभयोः सविकल्पकत्वनिर्विकल्पकत्वयोः ज्ञानानुव्यवसाये सत्त्वात् साङ्कर्यमिति दोषः भवति इति कृत्वा निर्विकल्पकत्वं सविकल्पकत्वं च न जातिः। चाक्षुषत्वादिना संकरापत्तेः। किंच चाक्षुषत्वं विहाय अनुमितौ सविकल्पकत्वं वर्तते, सविकल्पकत्वं विहाय चाक्षुषत्वं निर्विकल्पक चाक्षुषे वर्तते। उभयोः चाक्षुष निर्विकल्पके समावेशः, चाक्षुष सविकल्पके समावेशः इति साङ्कर्यं स्यात्। गौरिति सविकल्पकमपि गोत्वांशे निर्विकल्पकमेव। एवमेव यथा ज्ञानविषयकज्ञानम् अंशे निर्विकल्पकं सविकल्पकं च तथा गौः इत्याकारकं गोत्वविशिष्टज्ञानमपि गोत्वांशे निर्विकल्पकं, गोत्वांशे अन्यस्य विशेषणस्य अभानात्। गवांशे सविकल्पकं, गवि गोत्वरूपस्य विशेषणस्य भानात्। एवञ्च गौरिति सविकल्पकमपि गोत्वांशे निर्विकल्पकमेव। तत्र प्रकाराभानात्, तत्र गोत्वे अन्यस्य प्रकारस्य अभानात्। यदि गोत्वे अन्यः प्रकारः भासेत तर्हि तस्मिन्नपि प्रकारे अन्यः प्रकारो भासेते इति अनवस्थाख्यदोषः स्यात् इति एतावता निर्विकल्पकस्वरूपं निरूपितम्। अत्र प्रसङ्गात् प्रकारः निरूप्यते। निष्प्रकारकं ज्ञानं निर्विकल्पकं, सप्रकारं ज्ञानं सविकल्पकमिति उक्तं। तत्र प्रकारः द्विविधः भवति इति प्रकारविभागं वक्तुमारभते। प्रकारस्य द्विविधः विशेषणोपलक्षणभेदात्। विशेषणम् उपलक्षणमिति प्रकारः द्विविधो भवति। तत्र दण्डी पुरुषः इत्यत्र पुरुषे दण्डः प्रकारः, स च विशेषणमित्युच्यते।
काकवद्देवदत्तगृहम् इत्यत्र काकः उपलक्षणमित्युच्यते। अत्र विशेषणरूपः प्रकारः उपलक्षणरूपः प्रकारः उभावपि व्यावर्तकौ। दण्डीपुरुषः इत्यत्र दण्डः पुरुषे विद्यमानः दण्डरहितपुरुषात् व्यावर्तकः भवति। काकवद्देवदत्तगृहम् इत्यत्र देवदत्तगृहस्य इतरगृहापेक्षया व्यावर्तकः काकः भवति। एवञ्च विशेषणोपलक्षणयोः द्वयोरपि व्यावर्तकत्वे समाने सति कथं वा अनयोः भेदः भवितुमर्हति इति शङ्कते। ननु व्यावर्तकत्वाविशेषे कथं तयोर्भेदः इति। तत्र एवं वक्तुं शक्यते वा इति शङ्कते। व्यावर्तकत्वे सति सत् विशेषणम् असत् उपलक्षणं। यत् इतरव्यावर्तकं सत् तत्र विशेष्ये वर्तते तत् विशेषणं। यत् इतरव्यावर्तकं विशेष्ये नास्ति तत् उपलक्षणं। यथा दण्डीपुरुषः इत्यत्र दण्डः अदण्डपुरुषव्यावर्तकः पुरुषे सन् वर्तते, अतः दण्डः विशेषणं। काकवद्देवदत्तगृहमित्यत्र पूर्वं काकः आसीत्, इदानीं नास्ति। अथापि यत्र काकः आसीत् तत् देवदत्तगृहम् इति बोधयति। तत्र देवदत्तगृहस्य इतरगृहापेक्षया व्यावर्तकः काकः व्यावृत्तिज्ञानकाले गृहे नास्ति, अतः असन् भवति। अतः व्यावर्तकत्वे सति सत् विशेषणं, व्यावर्तकत्वे सति असत् उपलक्षणम् इति एवं लक्षणं भवितुमर्हति वा। यथा दण्डीपुरुषः कुरुणाक्षेत्रं, कुरुणाक्षेत्रमित्यत्र कुरुक्षेत्रमित्युच्यते। इतरक्षेत्रापेक्षया तस्य क्षेत्रस्य व्यावर्तकाः कुरुः भवति। कुरुः राजा इदानीं नास्ति। अविद्यमानस्यापि कुरोः तत्र क्षेत्रव्यावर्तकत्वं वर्तते किल। अतः एवम् अविद्यमानं सद्व्यावर्तकम् उपलक्षणं, विद्यमानं सद्व्यावर्तकं विशेषणम् इति भेदः अस्तु इति शङ्कायां तत्र वदति। काकवद्देवदत्तगृहं जटाभिस्तापसः इत्यादौ उपरिभ्राम्यतः काकस्य जटादेः सत्त्वेपि अविशेषणत्वात् उपलक्षणत्वाच्च। अत्र उपलक्षणलक्षणे अव्याप्तिर्भवति। काकवद्देवदत्तगृहम् इत्यत्र देवदत्तगृहस्य उपरि यदा काकः भ्राम्यति तदानीं काकवद्देवदत्तगृहम् इति वदति। अत्र काकः वर्तते। जटाभिस्तापसः इत्यत्र तापसः जटाविशिष्टः भवति, परन्तु विद्यमानस्यापि काकस्य एवं विद्यमानाया अपि जटायाः उपलक्षत्वम् अङ्गीक्रियते। यदि व्यावृत्तिकाले विद्यते तत् विशेषणम् इति यदि उच्यते तर्हि व्यावृत्तिकाले काकस्य जटायास्य विद्यमानत्वात् विशेषणत्वापत्तिः, अविद्यमानत्वविरहात् उपलक्षत्वं च न स्यात्। अतः एवं विशेषणोपलक्षणयोः भेदः वक्तुं न शक्यते। अत्र मूले जटादेः असत्त्वेपि इति वर्तते, जटादेः सत्त्वेपि इति पाठः साधुः। एवञ्च व्यावर्तकोपलक्षणयोः पूर्वोक्तरीत्या वैलक्षण्यं वक्तुं न शक्यते। तर्हि एवं भवतु, व्यावृत्तिबोधकाले व्यावर्तकं सत् विशेषणम्, असत् उपलक्षणम्। इतरापेक्षया भिन्नः इत्याकारकज्ञानकाले विशेष्ये यद्वर्तते तत् विशेषणम्, इतरात् भिन्नः इति बोधकाले विशेष्ये यन्नास्ति तत् उपलक्षणम् इत्येवं विशेषणोपलक्षणयोः भेदोपि वक्तुं न शक्यते। पूर्वोक्तरीत्या यदा देवदत्तगृहस्य उपरि काकः भ्राम्यते तदानीं
व्यावृत्तिबोधकाले काकस्य विद्यमानत्वात् विशेषणत्वापत्तिः असत्त्वाभावात् उपलक्षणत्वञ्च न स्यात्। तेन काकादीनां व्यावृत्तिबोधसमये सतां विशेषणत्वमेव व्यावृत्तिबोधसमये असताम् उपलक्षणत्वम्। अत एव काकैः जटाभिः कुरुणा इत्यादौ इत्थम्भूतलक्षणे तृतीयेति निरस्तम्। एतेषाम् आशयः व्यावृत्तिबोधसमये यद्वर्तते तद्विशेषणमेव, व्यावृत्तिबोधसमये यन्नास्ति तत् उपलक्षणम्। एवञ्च काकैः देवदत्तगृहं, जटाभिः तापसः, कुरुणाक्षेत्रम् इत्यादिस्थले काकजटादीनां व्यावृत्तिबोधकाले सत्त्वे विशेषणत्वमेव, असत्त्वे एव उपलक्षणत्वम्। एवञ्च इत्थम्भूतलक्षणे या तृतीया वर्तते तादृशतृतीयापि सत्त्वे सत्येव भवति विशेषणस्य। अतः इत्थम्भूतलक्षणे तृतीया इत्यपि सङ्गच्छते इति आशङ्क्य एतेन इदमपि निरस्तम्। यतः सतोपि कदाचित् उपलक्षणत्वम् अङ्गीक्रियते, यथा वा भ्राम्यतः काकस्य सतोपि उपलक्षणत्वम् अङ्गीक्रियते। अतः सत् विशेषणमित्युक्ते उपलक्षणायपि विशेषणलक्षणस्य अतिव्याप्तिः स्यात्। अतः एवं वक्तुं न शक्यते। तदेवाह व्यावृत्तिबोधसमये सतोपि उपरि भ्राम्यतः काकादेः अविशेषणत्वात् उपलक्षणत्वाच्च। तर्हि प्रकारान्तरेण लक्षणं शङ्कते। विशेष्यवृत्तित्वे सति प्रत्यायव्यावृत्तिसमानाधिकरणत्वे सति व्यावर्तकं विशेषणम्। इदानीं यः विशेष्ये वर्तते प्रत्याय्य विशेषणेन ज्ञातव्या या व्यावृत्तिः तदधिकरणे च वर्तते। एवञ्च प्रत्याय्या या व्यावृत्तिः तदधिकरणवृत्तित्वे सति विशेष्यवृत्तित्वे सति यत् व्यावर्तकम् इतरव्यावर्तकं तद्विशेषणम् इति एकं लक्षणं। यद्वा यत्र विशेष्यत्वावच्छेदेन व्यावृत्त्या वा यत् समानाधिकरणत्वेन प्रतीयते तत्र तद्विशेषणम्। अत्र काचन शङ्का भवति। लोहितः स्फटिकः इत्यत्र लौहित्यं विशेषणमिति अङ्गीक्रियते। स्फटिकस्य व्यावर्तकं लौहित्यं विशेषणमिति अङ्गीक्रियते, परन्तु लौहित्यं स्फटिके नास्ति। अतः विशेष्यवृत्तित्वे सति व्यावर्तकत्वं विशेषणत्वम् इत्युक्तौ लोहितस्फटिकः इत्यत्र विशेषणे लौहित्ये अव्याप्तिः स्यात् इति पर्यालोच्य प्रकारान्तरेण लक्षणं वदति। यद्वा यत्र विशेष्यत्वावच्छेदेन व्यावृत्त्या वा यत् समानाधिकरणं नाम विशेष्यत्वेन व्यावृत्त्या वा समानाधिकरणत्वेन यद् ज्ञायते तद्विशेषणम्। अत्र लौहितः स्फटिकः इत्यत्र यद्यपि विशेष्ये स्फटिके लौहित्यं नास्ति, एवं व्यावृत्त्यधिकरणे स्फटिके लौहित्यं नास्ति, अथापि लौहित्यं स्फटिके वृत्तितया प्रतीयते, अतः तद्विशेषणं भवति। एवञ्च विशेष्यत्वसमानाधिकरणतया वा व्यावृत्तिसमानाधिकरणतया वा यत् प्रतीयते तद्विशेषणम्। अतः लोहितस्फटिकः इत्यत्र लक्षणसमन्वयः भवति लौहित्ये। एवं दण्डीपुरुषः इत्यत्र पुरुषे विशेष्यत्वम् अस्ति, पुरुषे एव इतरपुरुषापेक्षया व्यावृत्तिश्च वर्तते। अतः विशेष्यत्वाधिकरणे व्यावृत्त्यधिकरणे च पुरुषे विद्यमानतया प्रतीयमानः दण्डः विशेषणं भवति। यत्र तु व्यावृत्त्यधिकरणे विशेष्ये च अविद्यमानतया प्रतीयते, यः प्रतीयते सः उपलक्षणमित्यङ्गीक्रियते। अत्र विशेष्यत्वं नाम प्रत्यायव्यावृत्त्यधिकरणत्वं। प्रत्याय्या या व्यावृत्तिः तदधिकरणत्वमेव विशेष्यत्वमित्युच्यते। जटाभिः तापसः इत्यादौ इति एवं रीत्या विशेषणलक्षणं वक्तुं शक्यते वा इत्याशङ्कायां
यद्यपि लोहितस्फटिकः इत्यादौ समन्वयः भवति, परन्तु जटाभिः तापसौ इत्यादौ उपलक्षणभूत जटासु अतिव्याप्तिः भवति। कुत इत्युक्ते अत्र तापसस्य विशेषत्वं वर्तते, इतरापेक्षया व्यावृत्तिस्य तापसे वर्तते। तस्मिन् तापसे जटायाः विद्यमानतया प्रतीयमानत्वात् विशेष्यत्वाधिकरणे व्यावृत्त्यधिकरणे च विद्यमानतया यत् प्रतीयते तद्विशेषणमित्युक्ते जटाभिस्तापसा इत्यत्र उपलक्षणीभूत जटास्वपि एतादृशविशेषणलक्षणसत्वात् विशेषणलक्षणस्य अतिव्याप्तिर्भवेत्। तदेव न हि तापसे न जटा वर्तते, तापसे जटा वर्तते किल। तर्हि एवं वदामः, विशेष्यत्वसमानाधिकरणतया व्यावृत्तिसमानाधिकरणतया च प्रतीयमानत्वे सति विशेष्यसमानविभक्तिकत्वं विशेषणत्वम् इति वदामः। जटाभिस्तापसः इत्यत्र जटानां विशेष्यवृत्तितया प्रतीयमानत्वसत्त्वेपि विशेष्यसमानविभक्तिकत्वं नास्ति। जटाशब्दस्य तृतीया विभक्त्यन्तत्वात् तापसशब्दस्य प्रथमान्तत्वाच्च। अतः विशेष्यसमानविभक्तिकत्वं समानविभक्तिकपदबोध्यत्वं विशेषणत्वम् इत्युक्ते पूर्वोक्तदोषः न भवति इति शङ्का। तत्र वदति एवं सति काकवद्देवदत्तगृहम् इत्यादौ उपलक्षणतेऽपि गतत्वात्। अत्र काकवत् देवदत्तगृहम् इत्यत्र काकः देवदत्तगृहस्य उपलक्षणं भवति। तस्य काकस्य विशेष्यसमानविभक्तिकपदबोध्यत्वं वर्तते, विशेष्यवृत्तितया प्रतीयमानत्वं च वर्तते इति उपलक्षणे काके विशेषणलक्षणस्य अतिव्याप्तिर्भवति। अतः इदमपि विशेषणलक्षणं न युक्तम्। अपि च विशेष्यवृत्तितया यदा न प्रतीयते तदानीमपि विशेषणत्वम् अङ्गीक्रियते। दण्डीदेवदत्तः इत्यत्र दण्डः विशेष्यवृत्तितया यदा न प्रतीयते तदानीमपि विशेषणमेव भवति। अत्र प्रतीतिघटितं विशेषणलक्षणं यदि उच्यते तर्हि अप्रतीतिदशायाम् अविशेषणत्वापत्तिः इति दोषो जायते। अतः इदमपि लक्षणं न युक्तं। तर्हि लक्षणान्तरं शङ्कते, अथ व्यावर्तकत्वे सति विशिष्टधीविषयत्वं विशेषणत्वम्। इदानीं विशेषणत्वं नाम किम् इति चेत् व्यावर्तकत्वे सति विशिष्टधीविषयत्वं। व्यावर्तकत्वं नाम व्यावृत्तिविषयकबोधजनकज्ञानप्रकारत्वं। दण्डीपुरुषः इत्यत्र पुरुषः इतरभिन्नः इत्याकारकव्यावृत्तिबोधं प्रति जनकं दण्डज्ञानं, तादृशजनकज्ञानविषयत्वं दण्डे वर्तते इति व्यावृत्तिप्रकारकबोधजनकज्ञानविषयत्वं व्यावर्तकत्वं। दण्डवान् इति दण्डे लक्षणसमन्वयः। व्यावर्तकत्वे सति विशिष्टधीविषयत्वं। दण्डविशिष्टपुरुषः इत्याकारकबुद्धिविषयत्वमपि दण्डे वर्तते। पुरुषः इतरव्यावृत्तः इत्याकारकबोधजनकज्ञानविषयत्वमपि वर्तते। अतः दण्डस्य विशेषणत्वं भवति। विशिष्टबुद्धिश्च न विशेषणत्वगोचरा गौरवात्। विशिष्टबुद्धिः इत्यस्यापि विशेषणविषयकबुद्धिः विशिष्टबुद्धिरित्येव अर्थः, न तु विशेषणत्वविषयकबुद्धिः इति। तत्र गौरवात्। किञ्च यदि विशिष्टबुद्धिः विशेषणत्वविषयिणी स्यात् तदानीम् अयं धर्मः विशेषणं वा उपलक्षणं वा इति सन्देहो न स्यात्। इदानीं दण्डविशिष्टः पुरुषः इति ज्ञाने जाते सति दण्डः उपलक्षणं वा विशेषणं वा इति सन्देहो जायते। यदि दण्डस्य विशेषणत्वमपि विशिष्टबुद्धौ विषयः स्यात् तर्हि इदं विशेषणं वा उपलक्षणं वा इति सन्देहो न स्यात्। अतः विशिष्टबुद्धिः न विशेषणत्वगोचरा बुद्धिः किन्तु विशेषणविषया बुद्धिः विशिष्टबुद्धिः। तथा च विशेषणविषयकधीविषयत्वं
व्यावर्तकत्वे सति विशेषणविषयकधीविषयत्वं विशेषणत्वम् इति शङ्का। अत एव न चाक्षुषत्वादिविरोधः। अत एव नाम विशिष्टबुद्धिर्नाम विशेषणत्वगोचरा बुद्धिः विशिष्टबुद्धिः इति न, किन्तु विशेषणविषया बुद्धिः विशिष्टबुद्धिः इति स्वीकारादेव दण्डीपुरुषः इति ज्ञानस्य चाक्षुषत्वम् उपपद्यते। यदि विशेषणत्वगोचरा बुद्धिः विशिष्टबुद्धिः तर्हि दण्डीपुरुषः इति ज्ञानस्य चाक्षुषत्वं न स्यात्। कुतः विशेषणत्वं न चक्षुषा ग्रहीतुं योग्यम्। अतः विशेषणत्वांशे चक्षुरिन्द्रियजन्यत्व अभावात् यद्यपि चक्षुरिन्द्रियेण दण्डः गृह्यते, पुरुषस्य गृह्यते, दण्डनिष्ठं विशेषणत्वं तु न गृह्यते। अतः दण्डीपुरुष इति ज्ञानस्य चाक्षुषत्वमपि न स्यात् यदि विशेषणत्वगोचरा बुद्धिः विशिष्टबुद्धिः स्यात्। तथा च व्यावर्तकत्वे सति विशेषणविशेष्य उभयविषयकधीविषयत्वं विशेषणत्वम्। उपलक्षणत्वे तु उपलक्षितं संस्थानादि विशिष्टधीविषयः न काकवत्वं। तर्हि उपलक्षणे इदं लक्षणं नास्ति इति इदानीम् उपपाद्यते। काकवद्देवदत्तगृहमित्यत्र काकवद्देवदत्तगृहमित्याकारकविशिष्टबुद्धि विषयत्वं वर्तते किल, तत्र विशिष्टबुद्धिविषयत्वं काकवत्वे नास्ति। कुतः इत्युक्ते काकवत्वेन उपलक्षितं यत् संस्थानादिकं तादृशसंस्थानादिकमेव विशिष्टधीविषयः भवति। काकवत्वं तु विशिष्टबुद्धिविषयो न भवति। कुतः इत्युक्ते तदभावेपि सत्त्वकाले एव काकवत्वं विषयः स्यात्। काक असत्त्वकाले काकवत्वं विषयः न स्यात्। इदानीं किं भवति, उपलक्षण असत्त्वकालेपि इदं काकवत्, इदं गृहं काकवत् इति काकवत्वविषयकं ज्ञानं जायते। तथा च काक अभावेपि काकवत्व आकारायाः प्रतीतेः जायमानत्वात् विशिष्टधी विषयत्वं यदि विशेषणत्वं स्यात् तर्हि काकाभावकाले विशिष्टधीविषयत्वसत्त्वेपि तस्यापि विशेषणत्वं स्यात् काकवत्वाकारविशिष्टबुद्धेर्जायमानत्वात्। न च शब्दोपस्थापितस्य कथं शाब्दज्ञानबहिर्भावः इति वाच्यम्। अत्र उपलक्षणस्थले उपलक्षितं संस्थानादिकमेव विशिष्टधीविषयो भवति, काकवत्वं विशिष्टधीविषयो न भवति इति यदुक्तं तत् कथं सङ्गच्छते। तत् शब्देन उपस्थापितस्य काकवत्वस्य शाब्दज्ञानविषयत्वं नास्ति इति कथं वक्तुं शक्यते इति शङ्का। तत्र वदति, अत्र व्याख्याता लिखति, यदि काकसत्त्वकाले तद्वत्वं विषयः स्यात् तदा काकाभावकाले काकवत्वाकारा तद्ग्रहधीः न स्यात्। कुतः काकाभावकाले बाधज्ञानस्य सद्भावात्, बाधज्ञानं तु काकवत्वाकारकबुद्धेः विरोधी भवति। अतः काकवत्वाकारा तद्ग्रहधीर्न स्यात् बाधेन तदनवगाहित्वात्। बाध अनवतारादिना तदवगाहित्वे च भ्रमत्वापत्तिः अन्यथा भ्रमत्वापत्तेः। अत्र काकवत्वाकारप्रतीतेः भ्रमत्वं तु वक्तुं न शक्यते परमात्मव्यवहारात् इति विषयः अत्र वर्तते। परन्तु इदानीम् उपलक्षणस्थले उपलक्षिताकारे एव भासते, उपलक्षणं तु न भासते इति उक्तं किल। तत्र शब्दात् प्रतीयमानस्य उपलक्षणस्य शाब्दज्ञाने भानं कुतो न भवति इत्युक्ते उपलक्षणस्थले तथैव नियमः। शब्दात् प्रतीयमानस्यापि शाब्दबोधे भानं न भवति इत्येव नियमः, तथा व्युत्पत्तिरस्ति।
तत्र उदाहरणं यथा वा गङ्गायां घोषः इत्यत्र गङ्गापदशक्योऽपि प्रवाहः सार्धबोधे विषयो न भवति, किन्तु तीरमेव विषयः भवति। एवञ्च शब्दादुपस्थापितस्यापि प्रवाहस्य यथा सार्धबोधविषयत्वं न भवति, तद्वत् शब्दादुपस्थितस्यापि काकवत्वस्य सार्धबोधविषयत्वं न भवति इति। किन्तु तीरत्वेन तीरविशेषे एव। अन्यथा यदि प्रवाहोऽपि तत्र विषयः स्यात् तर्हि गङ्गायां घोषे इत्यत्र तीरे या लक्षणा सा जहत्स्वार्था लक्षणा इति अङ्गीक्रियते अस्माभिः। अजहत्स्वार्था लक्षणा स्यात् शक्यार्थस्य अपरित्यागात्। न चैवम् उपलक्षणपदस्य लाक्षणिकत्वं यदि उपलक्षणं तावत् उपलक्षण आकारम् अविषयीकृत्यैव शाब्दबोधं जनयेत् तर्हि उपलक्षणसम्बन्धिपदार्थबोधकतया लाक्षणिकत्वमेव स्यात्। यथा गङ्गापदं शक्यार्थतीरबोधकतया लाक्षणिकं, शक्यार्थं परित्यज्य शक्यार्थसम्बन्धितीरबोधकतया लाक्षणिकं, तथा उपलक्षणपदं काकवत्पदमपि काकवत्वं परित्यज्य तत्सम्बन्ध्यर्थबोधकं भवति चेत् तदपि लाक्षणिकमेव किल भवेदिति शङ्कायां तदेव अशक्यस्य संस्थाने उपस्थापनात् शक्यार्थं काकवत्वं परित्यज्य तेन उपलक्षितस्य गृहसंस्थानादेरेव बोधनात् इति शङ्का तत्र वर्तते। उपलक्षण उद्यवस्थापित कारणान्तरजन्यसंस्थानोपस्थित्या तदन्वये तात्पर्यात्। उपलक्षणस्थले तावत् एवं तात्पर्यमस्ति, उपलक्षणविषयकज्ञानेन उपस्थापितं यत् संस्थानं गृहस्य विद्यमानं संस्थानं तादृशसंस्थान उपस्थितिर्भवति इति कृत्वा संस्थानस्यैव शाब्दबोधे अन्वयः न तु उपलक्षणस्य अन्वयः इति तादृशस्थले तात्पर्यम् अङ्गीक्रियते इति। नमैवं तथा व्युत्पत्तेर्सिद्धेः उपलक्षणस्थले उपलक्षणं परित्यज्यैव शाब्दबोधो भवति इति या व्युत्पत्तिः भवता उक्ता सा व्युत्पत्तिः असिद्धा इति। न हि उपलक्षणपदातिरिक्तम् उपलक्ष्योपस्थापकम् अस्ति इति उपलक्षणपदं स्वार्थम् उपस्थाप्य उपलक्ष्यम् उपस्थापयति इति लक्षणैव स्यात्। अत्र काकवद्देवदत्तगृहमित्यत्र काकवत् इति उपलक्षणपदं, देवदत्तगृहमिति उपलक्ष्यपदम्। अत्र देवदत्तगृहं काकवत्वञ्च पदाभ्याम् उपस्थाप्यते। तदतिरिक्तः गृहस्य यः संस्थानविशेषः तदुपस्थापकं पदं तु अत्र नास्ति। अतः भवता काकवत्वेन रूपेण गृहगतं संस्थानोपलक्षित इत्युक्ते संस्थानोपलक्षकस्य पदस्य अत्र अभावात् अत्र किं भवेत्, संस्थाने लक्षणा इति वक्तव्यं स्यात्। तदेव यथा उपलक्षणपदातिरिक्तम् उपलक्ष्योपस्थापकं पदमत्र नास्ति इति कृत्वा उपलक्षणपदं स्वार्थम् उपस्थाप्य उपलक्ष्यम् उपस्थापयति इति लक्षणैव स्यात्। अन्यथा लक्षणोच्छेदः। एतादृशस्थले शक्यार्थसम्बन्धि अर्थबोधस्थलेपि यदि लक्षणा नाङ्गीक्रियते तर्हि लक्षणायाः उच्छेदः स्यात्। घटो नास्ति इत्यत्र उपलक्षणस्य प्रतियोगिनः अभाविति विषयत्वात् नेत उपलक्ष्याभावाच्च। अत्र यद्यपि काकवद्देवदत्तगृहमित्यत्र यत्र काकः आसीत् अथवा अस्ति तत् देवदत्तगृहम् इत्युक्ते देवदत्तगृहस्य सन्निवेशविशेषः तत्र उपस्थापयितुं कथञ्चित् शक्येत। इदानीं घटो नास्ति इत्यत्र नञिपदोपस्थाप्य अभावे घटः उपलक्षणम् इति सर्वे अङ्गीकुर्वन्ति। घटोपलक्षितः अभावः इति। अत्र घटः उपलक्षणं भवति, अभावः उपलक्ष्यः भवति। अत्र अभावे उपलक्ष्यः नूतनः आकारः कोऽपि नास्ति। यथा काकवद्देवदत्तगृहमित्यत्र देवदत्तगृहे संस्थानविशेषः वर्तते, तद्वदत्र अभावे तादृशस्य उपलक्ष्यस्य आकारस्य अभावात् तत्र प्रतियोगिनः घटस्य उपलक्षणत्वं न स्यात्। यत्र उपलक्ष्यः अतिरिक्तः आकारः भवति तत्रैव उपलक्षणत्वम् इत्यङ्गीकारे
घटो नास्ति इत्यादौ प्रतियोगिनः घटादेः अभाव उपलक्षणत्वं यद् अङ्गीकृतं तन्न स्यात्। अतः एतादृशं विशेषण उपलक्षणयोः लक्षणं न सङ्गच्छते। तर्हि प्रकारान्तरेण लक्षणं शङ्कते। नापि व्यावर्तकत्वे सति क्रियान्वयी विशेषणं यत् विशेष्यस्य इतरपदार्थापेक्षया व्यावर्तकं भवति क्रियायाम् अन्वेति च तद्विशेषणं। यथा दण्डिपुरुषमानय इत्यत्र आनेन क्रियायां पुरुषः अन्वेति, एवं दण्डोपि अन्वेति, दण्डविशिष्टमेव पुरुषमानयति। अतः क्रियान्वयत्वं वर्तते दण्डस्य, पुरुषव्यावर्तकत्वं च वर्तते। अदण्डपुरुषापेक्षया पुरुषं व्यावर्तयति दण्डः। व्यावर्तकत्वे अस्ति क्रियान्वयित्वं विशेषणत्वम्। अन्यत् उपलक्षणं यत् क्रियान्वयी न भवति तत् उपलक्षणम् इति चेत् तथा वक्तुं न शक्यते। अत्र यो धर्मः क्रियायां नान्वेति तस्यापि विशेषणत्वम् इष्यते। यथा क्रियाहीने सुभगोऽयं दण्डी महाबाहुः, अयं देवदत्तः सुभगः दण्डी महाबाहुश्च इति उच्यते। अत्र क्रियावाचकं पदं किमपि नास्ति। क्रियावाचकपद अभावेपि पुरुषस्य दण्डः सुभगत्वं महाबाहुत्वम् इत्यादिकं विशेषणं भवति। यत् क्रियान्वयी तद्विशेषणमित्युक्ते क्रिया अनन्वयिनः सुभगत्वादेः विशेषणत्वं न स्यात्। किञ्च परम्परया उपलक्षणेपि क्रियान्वयित्वाच्च। इदानीम् उपलक्षणमपि उपलक्ष्यद्वारा क्रियायाम् अन्वेति इति उपलक्षणेपि अतिव्याप्तिः स्यात्। परम्परया इत्यस्य अवच्छेदकतया इत्यर्थः। यथा काकवतः देवगृहान् पश्य इत्यत्र क्रियायाम् अन्वयः देवदत्तगृहस्य वर्तते। तत्र क्रियान्वयित्वं देवदत्तगृहस्यैव दर्शनक्रियान्वयित्वम्। अथापि काकवतः इत्यस्य क्रियान्वयित्वं नास्ति, काकस्य नास्ति। अथापि क्रियान्वयी देवदत्तगृह अवच्छेदकतया व्यावर्तकतया काकस्यापि परम्परया क्रियान्वयित्वमस्ति इति कृत्वा क्रियान्वयी विशेषणमित्युक्ते उपलक्षणेपि एतादृशविशेषणलक्षणस्य अतिव्याप्तिः भवति। अतः एतदपि न युक्तं। तर्हि एवं भवतु। अथ अतद्व्यावृत्तिः वैशिष्ट्यं तथा च विशिष्टज्ञाने अतद्व्यावृत्तिर्विषयः न विशेषण उपलक्षणं वा। इदानीं किं वदति, अत्र विशिष्टज्ञानं सविकल्पकमित्युच्यते। विशिष्टज्ञानं नाम वैशिष्ट्यविषयकं ज्ञानं। वैशिष्ट्यं नाम अतद्व्यावृत्तिः। इदानीं पुरुषस्य दण्डवैशिष्ट्यं नाम किमित्युक्ते दण्डविशिष्टपुरुषापेक्षया यः भिन्नः तद्व्यावृत्तिः वर्तते पुरुषे। अतः तद्भिन्नव्यावृत्तिरेव दण्डवैशिष्ट्यं नाम। एवञ्च व्यावृत्तिरेव तावत् विशेषणं वा उपलक्षणं वा भवति। वैशिष्ट्य अतिरिक्तस्य दण्डादेः विशेषणत्वम् उपलक्षणत्वं च नाङ्गीक्रियते इति अयं पक्षः। तथा च विशिष्टधीकारणज्ञानविषयत्वे सति प्रत्यायव्यावृत्तिसमानाधिकरणं विशेषणमिति। विशिष्टधी कारणभूतं यज्ञानम् अयं दण्डविशिष्टः इत्याकारक बुद्धिं प्रति कारणं यज्ञानम् अतद्व्यावृत्तमिदमिति ज्ञानं तद्विषयत्वम् अतद्व्यावृतो वर्तते। तदेव च प्रत्यायव्यावृत्तिसमानाधिकरणं च भवति। अतः इदं विशेषणं भवतु इति। तन्न विशिष्टधीका नीलमुत्पलम् इत्यादौ अनील अनुल्लेखे अतद्व्यावृत्ति अनुल्लेखात् अनेन किं भवति, विशेषणत्वं नाम विशिष्टधीकारणीभूतज्ञानविषयत्वे सति प्रत्यायव्यावृत्तिसमानाधिकरणं विशेषणम् इति।
इदानीं दण्डविशिष्टपुरुषः इत्याकारकज्ञानं प्रति दण्डज्ञानं कारणं भवति। अतः विशिष्टबुद्धिकारणीभूतज्ञानविषयत्वं दण्डे वर्तते। एवं पुरुषे विद्यमाना या व्यावृत्तिः तादृशव्यावृत्ति समानाधिकरणत्वं व्यावृत्त्यधिकरणपुरुषवृत्तित्वं च वर्तते। इदमेव विशेषणत्वमिति स्वीकुर्मः। एवञ्च अतद्व्यावृत्ति बुद्धिजनकज्ञानविषयत्वे सति अतद्व्यावृत्तिसमानाधिकरणत्वं विशेषणत्वम् इति फलितम्। अत्र एतद् दूषणं वदति, इदानीं नीलमुत्पलम् इति सर्वे जानन्ति। अत्र उत्पले नीलरूपं विशेषणम् इति वर्तते। अत्र अतद्व्यावृत्तिः वैशिष्ट्यमिति यद्युच्यते, अत्र उत्पले नीलवैशिष्ट्यं नाम नीलेतरव्यावृत्तिः इति वक्तव्यम्। अत्र नीलेतर बोधकं पदमेव नास्ति। नीलम् इति नीलबोधकं पदं वर्तते। नीलेतरबोधकस्य पदस्य अभावात् नीलेतरव्यावृत्तिः इति उल्लेखः अत्र नास्ति इति कृत्वा नीलेतरव्यावृत्तिविषयकत्वम् एतादृशविशिष्टज्ञानस्य वक्तुं न शक्यते। किञ्च नीलं जानामि इति अनुव्यवसायः वर्तते। अत्र अनीलव्यावृत्तं न जानामि इति न कोऽपि व्यवहरति। नीलं जानामि इत्येव अनुभवति, न तु अनीलव्यावृत्तं जानामि इति। तथा च अनीलव्यावृत्तिः वैशिष्ट्यमित्युक्ते तादृशवैशिष्ट्यस्य अनुभवविषयत्वमेव नास्ति। किञ्च अतद्व्यावृत्तिः वैशिष्ट्यमित्युक्ते अपोहवादः स्यात्। बौद्धाः एव तथा अङ्गीकुर्वन्ति, नैयायिकास्तु तथा नाङ्गीकुर्वन्ति। अतः इदमपि लक्षणं न युक्तम्। अथ व्यावर्तकं साक्षात् सम्बद्धं नीलादि परम्परासम्बद्धं गृहोपरि भ्रमते काकादि। अत्र शिवादित्यमिश्राः इति गङ्गेशोपाध्यायात् प्राक् आसन्। ते तु सप्तपदार्थी इति कञ्चन ग्रन्थं रचितवन्तः। तस्मिन् ग्रन्थे विशेषणोपलक्षणयोः भेदः केनचित् प्रकारेण प्रतिपादितः। तं भेदम् इदानीम् अनूद्य तत्र दोषं वक्तुम् आरभते। ते किं वदन्ति, विशेष्ये साक्षात् सम्बद्धं व्यावर्तकं यद्भवति तत् विशेषणं। यथा नीलमुत्पलमित्यत्र विशेष्यम् उत्पलं, तत्र साक्षात् सम्बन्धेन नीलरूपं वर्तते, समवायसम्बन्धेन वर्तते। अतः विशेष्ये उत्पले साक्षात् सम्बन्धेन विद्यमानं नीलं विशेषणमित्युच्यते। विशेष्ये परम्परासम्बन्धेन सम्बद्धं यद्भवति तत् उपलक्षणं। यथा गृहस्य उपरि काकः भ्रमति, देवदत्तगृहस्य उपरि काकः भ्रमति। किं देवदत्तगृहं किम् इति कश्चित् पृच्छति, अयं समाधत्ते यस्य गृहस्य उपरि काकः भ्रमति तत् देवदत्तगृहमिति वदति। अत्र देवदत्तगृहस्य उपलक्षणं काकः, उपरि भ्रमन् काकः उपलक्षणं भवति। तस्य काकस्य गृहस्य च साक्षात् सम्बन्धो नास्ति, उपरि एव काकः वर्तते। अतः संयुक्तसंयोगपरम्परासम्बन्धेनैव काकः गृहसम्बद्धो भवति। अतः परम्परासम्बद्धेन विशेष्ये सम्बद्धः उपलक्षणं, साक्षात् सम्बन्धेन विशेष्ये सम्बद्धं विशेषणम् इति भेदः। अयं भेदः तैः श्लोकरूपेण उक्तः। अत्र तु श्लोकः इति न अज्ञात्वा मुद्रणं कृतमस्ति। तदेवं पठनीयं। व्यावर्तनीयमतितिष्ठति यद्धि साक्षात् एतद्विशेषणमतो विपरीतमन्यते दण्डीपुमानिति विशेषणम् अत्र दण्डः पुंसो न जातिरनुदण्डमसौ च तस्य। यद्यपि मयैव अस्य मुद्रणं कृतं, तदानीम् अयं श्लोकरूपः इति न ज्ञातमासीत्। प्राचीनग्रन्थे तथा आसीत् लिखितम्। इदानीं तु अयं श्लोकरूपाणि इमानि वाक्यानि। अत्र यद्धि व्यावर्तनीयं नाम विशेष्यं,
विशेष्यं यत् साक्षात् अधितिष्ठति नाम विशेष्ये साक्षात् यद्वर्तते एतद्विशेषणम् अत्र साक्षात् एवं तद्विशेषणमिति अस्ति यतः वृत्तभङ्गो भवति इति इदं वाक्यमिति भ्रमः आसीत् अतः साक्षात् एतद्विशेषणमिति पाठः अतो विपरीतमन्यते एतदपेक्षया भिन्नं साक्षात् सम्बन्धेन विशेष्य यन्नास्ति परम्परासम्बन्धेन अस्ति तत् अन्यत् नाम उपलक्षणं तस्य उदाहरणं दण्डीपुमान् इति विशेषणम् अत्र दण्डः पुंसः दण्डीपुमान् इत्यत्र पुरुषस्य दण्डः विशेषणं कुतः साक्षात् सम्बन्धेन संयोगसम्बन्धेन पुरुषे वर्तते न जातिः दण्डे विद्यमानाया दण्डत्वजातिः सा तु पुरुषस्य विशेषणं न भवति कुतः दण्डत्वं दण्डे वर्तते दण्डः पुरुषे वर्तते अतः स्वाश्रयाश्रितसम्बन्धेन दण्डत्वं पुरुषे सम्बद्धम् अतः परम्परया सम्बद्धमिदम् अतः साक्षात् सम्बद्धत्वाभावात् दण्डत्वं न विशेषणं साक्षात् सम्बद्धः दण्डे एव पुरुषस्य विशेषणं न जातिः विशेषणम् अनुदण्डमसौ च तस्य अनुदण्डनां दण्डे दण्डत्वरूपा या जातिः सा तु पुंसः न विशेषणमिति अन्वयः किन्तु असौ दण्डस्य विशेषणं दण्डे एव दण्डत्वमस्ति इति दण्डस्य विशेषणम् इति तदेव न जातिः अनुदण्डमसौ च तस्य इति साक्षात् सम्बन्धेन यद् वर्तते तत् विशेषणम् इति उक्तम् अत्र साक्षात् सम्बन्धो नाम कः इत्युक्ते सम्बन्धिद्वयातिरिक्त सम्बन्धघटक अभावे सति सम्बन्ध एव साक्षात् सम्बन्धः द्वयोर्वस्तुनोः मध्ये कश्चन सम्बन्धः भवति तस्मिन् सम्बन्धे सम्बन्धिद्वयात् अतिरिक्तः कोऽपि यदि न प्रविष्टः तदा साक्षात् सम्बन्धः इदानीं नीलमुत्पलं दण्डीपुरुषः अत्र पुरुषे दण्डः वर्तते दण्डस्य पुरुषस्य च संयोगः सम्बन्धः अत्र संयोगे दण्डपुरुषाभ्याम् अतिरिक्तः कोऽपि तत्र घटको न भवति अतः अयं साक्षात् सम्बन्धः इदानीं दण्डत्वस्य पुरुषस्य च सम्बन्धः स्वाश्रय आश्रयत्वं सम्बन्धः दण्डत्वस्य आश्रयः दण्डः तस्य आश्रयः पुरुषो भवति अत्र स्वाश्रयाश्रयत्वम् इत्यत्र दण्डत्वं पुरुषः एतदपेक्षया अतिरिक्तः यः दण्डः सः तद्घटको वर्तते अतः सम्बन्धिद्वया अतिरिक्तसम्बन्धघटक अभावे सति सम्बन्धः साक्षात् सम्बन्धः सम्बन्धिद्वयातिरिक्तसम्बन्धघटके सति सम्बन्धः परम्परासम्बन्धः स च स्वाश्रयाश्रयत्वादिरूपसम्बन्धः संयोगसमवायादिस्तु सम्बन्धिद्वयातिरिक्तसम्बन्धघटक अभावे सति सम्बन्धः इति कृत्वा साक्षात् सम्बन्धः इति अङ्गीक्रियते अत्र के साक्षात् सम्बन्धः इत्युक्ते तद्वदति संयोगः समवायः स्वरूपसम्बन्धः एवं ज्ञाने विषयत्वं सम्बन्धः एवं अभावस्य प्रतियोगिना साकं सम्बन्धः एते सर्वेपि सम्बन्धाः साक्षात् सम्बन्धाः भवन्ति एवञ्च तेषामपि विशेषणत्वमिति शिवादित्यमिश्राः शिवादित्यमिश्रमते संयोगसमवाय स्वरूपसम्बन्धेन संयोगेन वा समवायेन वा स्वरूपसम्बन्धेन वा यत् विशेष्ये वर्तते तत्सर्वं विशेषणमेव इति तेषां सिद्धान्तः दण्डः विशेषणं नीलोत्पलमित्यत्र नीलं समवायसम्बन्धेन उत्पले विशेषणं घटो नास्ति इत्यत्र प्रतियोगी अभावः प्रतियोगी स्वरूपसम्बन्धेन अभावे विशेषणं घटस्य ज्ञानमित्यत्र ज्ञाने घटः विषयतासम्बन्धेन विशेषणम् इति शिवादित्यमिश्राः वदन्ति तन्मतं दूषयति तन्न गौरनित्यः रूपवान् चलति रूपवती रसः इत्यादौ इदानीं गौः अनित्यः इति प्रयुज्यते अत्र गौः अनित्यः इत्यत्र गोत्वम् उपलक्षणं भवति
गोत्वविशिष्टः अनित्यः इत्युक्ते गोत्वस्यापि अनित्यत्वं भवेत्। तत्र गोव्यक्तिरेव अनित्या भवति, गोत्वं तु नित्यं, जातिः नित्या भवति। अतः गौरनित्या इति प्रयोगस्थले गोत्वम् उपलक्षणमिति अङ्गीक्रियते। एवं रूपवान् चलति इत्यत्र रूपवान् यः पदार्थः सः चलति इत्यर्थः। अत्र रूपविशिष्टः चलति इति वक्तुं न शक्यते। कुतः रूपेपि चलनम् अन्वीयात्, रूपस्य चलनं न भवति क्रियाशून्यत्वात्। यत् गौरनित्यः इत्यत्र गोत्वम् उपलक्षणं, रूपवान् चलति इत्यत्रापि रूपम् उपलक्षणम्। एवं रूपवती रसः, रूपवती फले रसः अस्ति इत्युच्यते। अत्रापि रूप उपलक्षिते फले रसः इत्यर्थः, न तु रूपविशिष्टे रसः इति। तथा रूपेपि रसः भवेत्। अतः इत्यादौ जातेः रूपस्य च साक्षात् सम्बन्धः वर्तते, अथापि उपलक्षणत्वमेव अङ्गीकृतं। यत् साक्षात् सम्बद्धं तत् विशेषणमित्युक्ते एतादृश गोत्ररूपादीनामपि विशेषणत्वं स्यात्। किञ्च लोहितः स्फटिकः, इदानीं स्फटिकः स्वच्छः श्वेतरूपवान् भवति। तत्पार्श्वे यदि जपाकुसुमं निक्षिप्यते तर्हि जपाकुसुमगतं लौहित्यं स्फटिके भासते, तदा लोहितस्फटिकः इति बुद्धिर्जायते। अत्र स्फटिके लौहित्यं विशेषणमिति वदामः, परन्तु लौहित्यस्य स्फटिके साक्षात् सम्बन्धः एव नास्ति। लौहित्याश्रये जपाकुसुमसम्बन्धात्, जपाकुसुमसम्बन्धः इति परम्परासम्बन्धः एव वर्तते। साक्षात् सम्बद्धं यत् तदेव विशेषणमित्युक्ते लोहितस्फटिके इत्यादौ लोहितत्वस्य स्फटिके साक्षात् सम्बन्धविरहात् तस्य विशेषणत्वं न स्यात्। अतः शिवादित्यमिश्रोक्तं लक्षणमपि न समीचीनं। तर्हि अन्यदेकं लक्षणम् अनूद्य तदपि दूषयति। अथ अन्वयप्रतियोग्युपस्थापकतया अन्वितम् उपलक्षणं साक्षादन्वितं विशेषणम्। अत्र अन्वयस्य यः प्रतियोगी तत् उपस्थापकतया तज्ज्ञापकतया अन्वितं यद्भवति तत् उपलक्षणं, साक्षात् अन्वितं यद्भवति तत् विशेषणम्। इदानीं काकवद्देवदत्तगृहम् इत्यत्र अन्वयप्रतियोगी काकवद्देवदत्तगृहं तिष्ठति अथवा काकवद्देवदत्तगृहं पश्य इति वदति। अत्र दर्शनक्रियायां यः अन्वेति देवदत्तगृहम् अन्वेति, कर्मतया अन्वेति। अतः अन्वयप्रतियोगी देवदत्तगृहं, तज्ज्ञापकः काको भवति। अतः देवदत्तगृहरूपसंस्थान उपस्थापकतया अन्वितं काकादिकम् उपलक्षणं भवति। साक्षादन्वितं दण्डीपुरुषः इत्यत्र नीलम् उत्पलम् इत्यत्र च दण्डनीलादिकं साक्षात् अन्वितं भवति, अतः तद्विशेषणं। काकादेः संस्थानाद्युपस्थापकतया उपयोगात्, संस्थानं नाम गृहस्य सन्निवेशविशेषः। अथतात्वे दण्डादिवत् विशेषणत्वमेवेति चेन्न उपलक्षणस्य लाक्षणिकत्व आपत्तेः। इदानीम् उपलक्षणं तावत् लाक्षणिकमिति वक्तव्यं स्यात्। कुतः इत्युक्ते अन्वयप्रतियोग्युपस्थापकतया अन्वितम् इति कथनात् तस्य लाक्षणिकत्वमेव भवेत्। प्रतियोगिनः अभावे धर्मान्तर अनुपनयाच्च किञ्चिदस्ति उपस्थापकतया यदन्वितं तत् उपलक्षणमित्यङ्गीकारे उपलक्षणपदं लाक्षणिकं स्यादिति वदति। यथा वा गङ्गायां घोषः इत्यत्र घोषपदार्थे तीरमन्वेति, अतः घोषपदार्थ अन्वयप्रतियोगी तीरस्य उपस्थापकं गङ्गापदम्। अन्वयप्रतियोग्युपस्थापकतया गङ्गापदं यदा लाक्षणिकं तद्वत् काकवद्देवदत्तगृहं पश्य इत्यत्र दर्शनक्रियायाम् अन्वेति यत् देवदत्तगृहं तदुपलक्षकत्वं काकवत्पदस्य यदि अङ्गीक्रियते, स्वयं च यदि इतरपदार्थे नान्वेति
इतरपदार्थ अन्वितमर्थम् उपस्थापयति इति कृत्वा उपलक्षणमिति अङ्गीक्रियते तर्हि गङ्गापदवत् उपलक्षणभूतं काकवत्पदमपि लाक्षणिकं भवेत्। किञ्च घटो नास्ति इत्यत्र घटः अभावे उपलक्षणमिति सिद्धान्तः। तत्र प्रतियोगिनः घटस्य अन्वयप्रतियोगी उपस्थापकत्वं नास्ति। अतः धर्मान्तरस्य अनुपस्थापनात् यथा वा काकवद्देवदत्तगृहमित्यत्र देवदत्तगृहे विद्यमानं संस्थानविशेषम् उपस्थापयति इति कथञ्चित् अन्वयप्रतियोगी उपस्थापकत्वं वक्तुं शक्यते। अत्र तु अभावे धर्मान्तरस्य अन्वयप्रतियोगिनः अनुपस्थापनात् प्रतियोगिनः उपलक्षणत्वं न स्यात्। तर्हि अन्यलक्षणम् अनुवदति। अथ व्यावृत्तिबुद्धिसमये विशेषसम्बद्धं व्यावर्तकं विशेषणं। यदा व्यावृत्तिबुद्धिः जायते यस्मिन् काले विशेष्यस्य इतरपदार्थात् व्यावृत्तिबुद्धिः जायते तस्मिन् काले विशेषसम्बद्धं व्यावर्तकं व्यावृत्तिबुद्धिजनकं यद्भवति तद्विशेषणं। यदा व्यावृत्तिबुद्धिर्जायते तस्मिन् काले विशेष्य असम्बद्धं सति यद्व्यावर्तकं तदुपलक्षणं। दण्डीदेवदत्तः इत्यत्र देवदत्तः अदण्ड्यपेक्षया भिन्नः इति व्यावृत्तिबुद्धिकाले विशेष्ये पुरुषे सम्बद्धः दण्डः व्यावर्तको भवति इति विशेषणं भवति। व्यावृत्तिबुद्धिकाले विशेष्य असम्बद्धं सद्व्यावर्तकम् उपलक्षणं। यथा जटाभिस्तापसः इत्यत्र वा काकवद्देवदत्तगृहम् इत्यत्र वा काकानां वा जटानां वा व्यावृत्तिबुद्धिकाले विशेष्ये सम्बन्धः अस्ति चेत् विशेषणमेव तत्। व्यावृत्तिबुद्धिकाले विशेष्ये सम्बन्धः नास्ति चेत् तद् उपलक्षणमेव। न च जटा यदा यत्र अस्ति तदा तत्र उपलक्षणं। जटा वर्तते चेत् तद् उपलक्षणं न भवति। पूर्वं जटा आसीत् इदानीं तापसः परं वर्तते तदानीमेव जटा उपलक्षणमिति वक्तुं शक्यते। अत एव तत्रैव तदैव सम्बन्धसमये विशेषणम् असम्बन्धसमये उपलक्षणं। विशेष्यसम्बन्धसमये स एव विशेषणमित्युच्यते। विशेष्येण सम्बन्ध असमये तु उपलक्षणमित्युच्यते इति। तन्न रूपवति घटे रसः। अत्र रूपवति घटे रसः इत्यत्र रूपम् उपलक्षणं न तु विशेषणं। पूर्वोक्तरीत्या रूपविशिष्टे घटे रसः इति स्यात् रूपेपि रसः भवेदिति कृत्वा रूप उपलक्षिते घटे रसः इति अङ्गीक्रियते। अत्र रूपस्य उपलक्षणत्वं वक्तव्यम्। इदानीं रूपं तावत् रूपशून्यवस्तुपेक्षया व्यावर्तकं भवति। घटस्य व्यावर्तकं भवति। अत्र घटस्य इतरापेक्षया व्यावृत्तिबुद्धिकाले घटे रूपं वर्तते एव। व्यावृत्तिबुद्धिकाले यद्वर्तते तद्विशेषणमित्युक्ते रूपवति घटे रसः इत्यादौ रूपस्यापि विशेषणत्वं प्रसज्यते। किञ्च अयं दण्डी आसीत् इति वदति। इदानीं पुरुषः दण्डरहितः पूर्वं दण्डवान् आसीत्। अयं दण्डी आसीत् इत्यत्र इति ज्ञाने दण्डः उपलक्षणम् इति अङ्गीक्रियते। परन्तु दण्डी आसीत् इति ज्ञानम् इदानीं भवति। इदानीमेव अस्मिन् पुरुषे अदण्डात् पुरुषात् व्यावृत्तिबुद्धिर्भवति। व्यावृत्तिबुद्धिकाले यत् नास्ति तत् उपलक्षणमित्युच्यते चेत् अयं दण्डी आसीत् इत्यत्र दण्डस्य विशेषणत्वम् अङ्गीक्रियते। परन्तु इदानीं व्यावृत्तिबुद्धिकाले दण्डः नास्ति। आसीत् दण्डी आसीत् इदानीं दण्डो नास्ति। व्यावृत्तिबुद्धिकाले असत् उपलक्षणमित्युक्ते दण्डी आसीत् इत्यत्र दण्डस्य उपलक्षणत्वं स्यात्। विशेषणत्वम् इष्यते तन्न स्यात्। व्यावृत्तिबुद्धिकाले दण्डस्य असत्वात् एतेन पूर्वोक्तदोषवशात् यत्र यत् विशेष्यतावच्छेदकधर्मेण व्यावृत्त्या वा समानाधिकरणत्वेन प्रतीयते
तत्र तद्विशेषणमित्यपि प्रत्युक्तं। विशेषितावच्छेदकधर्मः पुरुषत्वं, पुरुषत्वेन वा व्यावृत्त्या वा पुरुषे विद्यमानया इतरभेदेन वा विद्यमानेन इतरभेदेन वा समानाधिकरणतया एकाधिकरणवृत्त्यतया यत् प्रतीयते तत् विशेषणं। दण्डीपुरुषः इत्यत्र विशेषितावच्छेदकं पुरुषत्वं, पुरुषत्वाधिकरणे पुरुषे विद्यमानः दण्डः, विद्यमानतया दण्डः प्रतीयते। एवं पुरुषे व्यावृत्तिः वर्तते, तद्वृत्तितया च दण्डः प्रतीयते। अतः इदं विशेषणम् इत्यस्तु इति चेत् दण्ड्यासीत् इत्यत्र दण्डस्य विशेषितावच्छेदकधर्म समानाधिकरणत्वं नास्ति, समानाधिकरणतया प्रतीतिर्नास्ति, तत्र तद्विशेषणमित्यपि प्रत्युक्तं। तदेव समानाधिकरणत्वं नास्ति इति कृत्वा दण्ड्यासीत् इत्यत्र पुरुषः वर्तते, दण्डो नास्ति, विशेष्यत्वं पुरुषे, विशेषत्वाधिकरणपुरुषवृत्तित्वं दण्डस्य नास्ति इति कृत्वा समानाधिकरणतया यत् प्रतीयते तद्विशेषणमित्युक्ते अत्र दण्डस्य समानाधिकरणतया प्रतीतिर्नास्ति इति विशेषणत्वं न स्यात्। अतः इदमपि लक्षणं न युक्तम्। एतावता विशेषणोपलक्षणयोः अनेकानि लक्षणानि आशङ्क्य तेषु लक्षणेषु दोषाः उक्ताः। इतः परं स्वयं निर्दुष्टं दोषरहितं विशेषणलक्षणम् उपलक्षणलक्षणं च वक्तुम् आरभते। अत्र पञ्चलक्षणानि अनेन विवक्षितानि। अत्रोच्यते दण्डीपुरुषः इति ज्ञानानन्तरं दण्डवती अदण्डव्यावृत्तिः अवगम्यते। इदानीम् अयं पुरुषः दण्डी इति ज्ञानं जायते। तदनन्तरं किं भवति, अयं पुरुषः अदण्डात् व्यावृत्तः, दण्डरहितात् पुरुषात् भिन्नः इति ज्ञानं जायते। अतः किमागतम् इदानीं, प्रत्याय्य व्यावृत्त्यधिकरणता पुरुषस्य दण्डेन अवच्छिद्यते। प्रत्याय्या नाम ज्ञापनीया या व्यावृत्तिः तदधिकरणता पुरुषे वर्तते, सा च पुरुषनिष्ठाधिकरणता दण्डावच्छिन्ना भवति। न पुरुषत्वेन अतिव्याप्तेः। इदानीं दण्डविगमदशायामपि तस्मिन्नेव पुरुषे दण्डस्य सत्त्वात् व्यावृत्त्यधिकरणतायाः सत्त्वात् पुरुषनिष्ठा व्यावृत्त्यधिकरणता दण्डेनैव अवच्छिद्यते, न तु पुरुषत्वेन। यदि पुरुषत्वेन अवच्छिद्येत तर्हि दण्ड अभावदशायामपि व्यावृत्त्यधिकरणता स्यात्, अतः अवच्छिद्यते। उपलक्षणे तु गृहतापसादिनिष्ठप्रत्यायव्यावृत्त्यधिकरणता न काकजटादिभिः अवच्छिद्यते। इदानीं गृहे काकः, तापसे जटा वर्तते। इदानीं काकेन अस्य गृहस्य गृहान्तरात् व्यावृत्तिर्भवति, जटया च तापसस्य इतरात् व्यावृत्तिर्भवति, इतरस्मात् व्यावृत्तिर्भवति। अतः प्रत्याय्या या व्यावृत्तिः तदधिकरणता गृहनिष्ठा तापसनिष्ठा च न काकेन वा जटया वा अविच्छिद्यते। कुतः, काकजटयोः अभावेपि व्यावृत्तिप्रतीतेः इतरपुरुषापेक्षया व्यावृत्तेः प्रतीयमानत्वात्। किन्तु संस्थानविशेषवत्वादिना अत्र पुरुषे कश्चन आकारविशेषः वर्तते किल, तादृश आकारविशेषवत्वेनैव इतरव्यावृत्त्यधिकरणता भवति, व्यावृत्त्यधिकरणता प्रतीयते। एवञ्च किमागतं, प्रत्याय्यव्यावृत्ति अधिकरणतावच्छेदकत्वे सति व्यावर्तकं विशेषणं तदन्यद्व्यावर्तकम् उपलक्षणम्। इदानीं लक्षणसमन्वयः क्रियते। दण्डीपुरुषः इत्यत्र दण्डरूपेण विशेषणेन पुरुषस्य इतरव्यावृत्तिः प्रत्याय्यते। एवञ्च प्रत्याय्या या इतरव्यावृत्तिः तादृशव्यावृत्त्यधिकरणता या पुरुषनिष्ठा तदवच्छेदकत्वं दण्डे वर्तते।
एवं व्यावर्तकत्वं च वर्तते इति दण्डः विशेषणं। तदन्यत् व्यावर्तकम् उपलक्षणं। काकवद्देवदत्तगृहमित्यत्र प्रत्याय्या या व्यावृत्तिः तदधिकरणतावच्छेदकत्वं काकादेः नास्ति। काका अभावेपि व्यावृत्तिप्रतीतः इत्युक्तम्। अतः व्यावर्तकत्वसत्त्वेपि प्रत्यायव्यावृत्त्यधिकरणतावच्छेदकत्वं काकादौ नास्ति इति तेषां न विशेषणत्वं किन्तु उपलक्षणत्वमेव। व्यावृत्त्युल्लेखानन्तरमेव विशेषणत्वबुद्धिः। इदानीं व्यावृत्तिघटितं यदि विशेषणलक्षणमुच्यते तर्हि व्यावृत्तिः यदा नोल्लिख्यते तदा विशिष्टबुद्धौ विशेषणत्वं न भासेत। दण्डीपुरुषः इति विशिष्टबुद्धौ दण्डस्य विशेषणत्वं भासते। इतरव्यावृत्तिघटितं लक्षणमुच्यते चेत् इतरव्यावृत्तिः शब्देन नोल्लिख्यते। दण्डीपुरुषः इत्यत्र इतरव्यावृत्तिः शब्देन नोल्लिख्यते। शब्देन अनुल्लेखदशायामपि विशेषणत्वबुद्धिर्जायते किल। सा बुद्धिः एतादृशलक्षणे कथं स्यात् इति शङ्का। तत्र वदति एतल्लक्षणानुसारेण दण्डः विशेषणम् इति बुद्धिः यदा भवति इत्युक्ते पुरुषे व्यावृत्तिज्ञानानन्तरमेव भवति। पुरुषे इतरव्यावृत्तिज्ञानानन्तरमेव दण्डस्य विशेषणत्वबुद्धिर्भवति, न तु ततः पूर्वं। व्यावृत्त्युल्लेखानन्तरमेव विशेषणत्वबुद्धिः। तदा आचार्याः उदयनाचार्याः वदन्ति सदसद्वा समानाधिकरणं व्यवच्छेदकं विशेषणं। समानाधिकरणं नाम विशेष्यत्वसमानाधिकरणमित्यर्थः। विशेष्याधिकरणवृत्ति विशेष्यवृत्ति व्यावृत्तिसमानाधिकरणं। व्यावृत्तिः यत्र पुरुषे भवति तत्र विद्यमानं सत् तत्र विद्यमानं वा भवतु असद्वा भवतु व्यावर्तकं भवति चेत् तद्विशेषणं। व्यधिकरणम् उपलक्षणम् इति अस्य अर्थः। स्वाधिकरणमात्रवृत्ति व्यावृत्तिबोधकत्वम् इदं विशेषणमित्यर्थः। इदानीं स्वं नाम दण्डः, दण्डस्य अधिकरणं पुरुषः। तादृशपुरुषवृत्तिः या व्यावृत्तिः इतरपुरुषात् व्यावृत्तिः तद्बोधकत्वं दण्डे अस्ति। इदमेव विशेषणत्वम्। अथवा स्वावच्छिन्नाधिकरणताक व्यावृत्तिबोधकत्वं स्वं नाम दण्डः। दण्डावच्छिन्ना या पुरुषनिष्ठा अधिकरणता तादृश अधिकरणताका या व्यावृत्तिः पुरुषः इतरभिन्नः इत्याकारकव्यावृत्तिः तादृशव्यावृत्तिबोधकत्वं दण्डे वर्तते। स्व अनधिकरणाधिकरणक व्यावृत्त्यबोधकत्वे सति व्यावृत्तिबोधकत्वम्। इदानीं स्वं नाम दण्डः। दण्डस्य अनधिकरणम् अन्यः पुरुषः। तरधिकरणकव्यावृत्तिं न बोधयति, स्वाधिकरणाधिकरणकव्यावृत्तिमेव बोधयति दण्डः। उपलक्षणं किं करोति इत्युक्ते उपलक्षण अनधिकरणेपि व्यावृत्तिं बोधयति। अतः उपलक्षणात् विशेषणस्य भेदः इति उदयनाचार्याः प्राहुः।